सर्वेभ्यः श्रोतृभ्यः नमो नमः। साप्ताहिकी इत्येतस्मिन् कार्यक्रमे भवतां समेषां स्वागतम्। अहमस्मि कार्यक्रमस्योद्घोषिका ऋचा झा। अस्मिन् कार्यक्रमे वयं भवद्भ्यः सर्वेभ्यः संस्कृतभाषायाः संस्कृतेः च विविधाः पक्षाः प्रस्तुमः। अनेन कार्यक्रमेण भवतां ज्ञानस्य वर्धनं भविष्यति, भवन्तः आनन्दस्य अनुभवं करिष्यन्ति इति आशास्यते। श्रोतारः, यथा वयं जानीमः यत् संस्कृतसाहित्ये सुभाषितं तानि अमूल्यानि रत्नानि सन्ति यानि अस्माकं जीवने दिशां प्रेरणां च ददति। ज्ञानमेव सर्वं यथोच्यते अपि न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। अतः आगच्छन्तु कार्यक्रमस्य प्रारम्भं सुभाषितेन कुर्मः, यच्च प्रस्तौति अस्माकं सहयोगिनी निधिः झा। कश्चित् कस्यचिन्मित्रं न कश्चित् कस्यचित् रिपुः, अर्थस्तु निबध्यन्ते मित्राणि रिपवस्तथा। अर्थात न कोई किसी का मित्र है और न ही शत्रु। कार्यवश ही लोग मित्र और शत्रु बनते हैं। धन्यवाद। सम्यक्। इदानीम् अग्रिमं प्रसङ्गप्रभागं प्रति गच्छामः, यत्र निधिः तिवारी प्रस्तौति भवान्यष्टकमिति। न तातो न माता न बन्धुर्न दाता, न तातो न माता न बन्धुर्न दाता, न पुत्रो न पुत्री न भृत्यो न भर्ता, न जाया न विद्या न वृत्तिर्ममैव, न जाया न विद्या न वृत्तिर्ममैव। गतिस्त्वं गतिस्त्वं त्वमेका भवानी, भवाब्धाव पारे महादुःखभीरो, पपाता प्रकामी प्रलोभी प्रमत्तः, कुसंसारपाश प्रबद्धः सदाहं, कुसंसार पाश प्रबद्धः सदाहं। गतिस्त्वं गतिस्त्वं त्वमेका भवानी, न जानामि पुण्यं न जानामि तीर्थं, न जानामि मुक्तिं लयं वा कदाचित्, न जानामि भक्तिं व्रतं वापि मातर्, जानामि भक्तिं व्रतं वापि मातर्। गतिस्त्वं गतिस्त्वं त्वमेका भवानी, गतिस्त्वं गतिस्त्वं त्वमेका भवानी। अहो सत्यम्, अस्मिन् जगति माता भवानी एव सन्मार्गाय गतिः। सम्प्रति सप्ताहस्य प्रमुखाः वार्ताः आदाय उपस्थिता अस्ति सुषमा कुमारी। आगच्छन्तु जानीमः साप्ताहिकी वार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना नवदिल्ल्यां सिंगापुर राष्ट्रपतिना थर्मन् षण्मुगरत्नं वर्येण समं मेलनं विहितम्। राष्ट्रपति षण्मुगरत्नं राष्ट्रपतिवर्यया द्रौपदी मुर्मू सार्धं सम्भाषणम् अपि विहितम्। गृहमन्त्रिणा अमितशाहेन 7 विमानपत्तनेषु फास्ट ट्रैक इमिग्रेशन ट्रस्टेड ट्रैवलर इत्यस्य कार्यक्रमस्य शुभारम्भः विहितम्। वायोः गुणवत्ता पुनः दूषितश्रेण्याम् आगमनात् दिल्ली एनसीआर क्षेत्रेषु चतुर्थश्रेण्याः ग्रैप् नियमः प्रभावीभूतो जातः। कठोरतम प्रतिबन्धाः पुनः स्थापिताः सन्ति। इस्राएल हमास देशयोर्मध्ये गजायां युद्धविरामः बन्धकानां मुक्तिसम्बद्ध सन्धिपत्रे सहमतिः जातास्ति। अमेरिका देशेन भाभा परमाणु अनुसन्धान केन्द्रं समेत्य भारतीय समवायैः प्रतिबन्धः अपसारितः। प्रयागराज महाकुम्भमेलके भव्य सांस्कृतिक आयोजनं संस्कृतेः महाकुम्भः इति प्रारब्धम्। भारतीय पुरुष महिला दले खो खो विश्व चषक प्रतियोगितायाः प्रागुपान्त्यचक्रं प्रविष्टे। अस्तु श्रोतारः, यथा जानीमो वयं
यज्ञानमेव परमं बलम्। अतः अग्रिमे ज्ञानविज्ञानप्रभागे अस्माकं ज्ञानस्य संवर्धनाय अद्य अस्माभिः सह उपस्थितो अस्ति अस्माकं सहयोगिना जतिन शर्मणा सह असमप्रदेशस्य संस्कृतभाषा विज्ञानविषयज्ञः भारतीय शिक्षा मन्त्रालये असमीया भाषायाः अनुवादकत्वेन कार्यरतः च दीपङ्कर भट्टाचार्यः। अयि प्रियाः श्रोतारः, अद्य अस्माभिः साकम् आकाशवाण्यां ज्ञानविज्ञान साक्षात्कार प्रभागे उपस्थिताः वर्तन्ते भारतीय शिक्षा मन्त्रालये इह असमीया भाषायाः अनुवादकत्वेन कार्यरतः श्रीमान् दीपाङ्कर भट्टाचार्य महोदयः। श्रीमान्, अत्र स्वागतमस्ति भवताम् अस्मिन् संस्कृत साप्ताहिकीति कार्यक्रमे। धन्यवादाः, नमांसि। अस्तु महोदय, अस्माकं श्रोतारः ज्ञातुमिच्छन्ति यत् राष्ट्रिय शिक्षा नीत्यां संस्कृतस्य स्थितेः वर्तमानसमये किं महत्त्वमिति कृपया प्रतिपाद्यताम्। एवं, तत्र यथोक्तं दण्डिना इदम् अन्धतमः कृत्स्नं जायेत भुवनत्रयं यदि शब्दाः वयं ज्योतिरासंसारं न दीप्यते। तथैव राष्ट्रिय संस्कृतनीत्यां भाषाविषये दत्तमिदानीं महत्प्राधान्यं। प्रायशः 6,200 भाषा इति अस्य पदस्य व्यवहारः कृतः। तदनन्तरं संस्कृतस्य अथवा संस्कृतम् इति अस्य पदस्य एव व्यवहारः तत्र राष्ट्रिय संस्कृतनीत्यां 23 संख्यकम् अस्ति। अस्तु, इण्डियन् क्लासिकल् लैंग्वेजेस् अथवा भारतीय शास्त्रीय भाषा इति अस्य पदस्य व्यवहारः 12 तत्र जातम्। तर्हि अनेनैव ज्ञातं कियत् तत्र प्राधान्यं भाषाविषये प्रदत्तमिति। तत्र राष्ट्रिय संस्कृतनीत्यां 4थे अध्याये 22तमे अध्याये च भाषाविषयकं बहु कथितमस्ति। मूलतः 4थे अध्याये 16 पुटे तत्र सर्वभारतीयस्तरे अभिधाननिर्माणविषये संस्कृतात् अथवा शास्त्रीय भाषाभ्यः एव शब्दग्रहणं कर्तव्यम् इति स्पष्टत्वेन तत्र उल्लिखितमस्ति। तदनन्तरं पुनः तस्मिन्नेव अध्याये अर्थात् 4थे 18तमे पुटे SSS अर्थात् सिम्पल् स्टैण्डर्ड् संस्कृत सरलमानकसंस्कृतस्य तत्र अध्ययनं वा STS संस्कृत ट्रू संस्कृत संस्कृतेन संस्कृतम् इति अनेन मार्गेण कर्तव्यमिति स्पष्टतया उल्लिखितम्। एवं पुनः 22तमे पुटे अथवा अध्याये 15 पैरा मध्ये तत्र पाठशाला विश्वविद्यालयात् मेन् स्ट्रीम् अथवा मुख्य स्रोते कथं नो संस्कृतस्य प्रयोगः कर्तव्यम् इति तद्विषये स्पष्टतया उल्लिखितम्। किमधिकं तत्र 22तमे पुटे 20 इति पैराग्राफ् मध्ये स्पष्टतया उल्लिखितं यत् भारतीय भाषाणां ज्ञानम् एव रिक्रूट्मेण्ट् यदा नियुक्तिः भविष्यति तस्मिन् समये मुख्य मार्गः भविष्यति, मुख्यः स्तरः भविष्यति, प्रमाणत्वेन गृह्यते च इति तत्र भावः उपस्थापितः। इत्थम् अनया ज्ञायते यत् राष्ट्रिय संस्कृतनीत्यां प्रायशः संस्कृतस्य शास्त्रीय भाषाणां च ये खलु याः भाषाः पुनः संस्कृत आधारिताः एव प्रायशः तासां सर्वासां मूर्धन्यत्वं तत्र प्रतिपादितम्। सत्यं महोदय। अस्तु तावत् महोदय, वयं ज्ञातुमिच्छामः यत् भारतीय ज्ञानपरम्परायां संस्कृतस्य सम्भावितशोध क्षेत्रविषये उत वा अनुन्मेषितशोधक्षेत्रविषये भवतः के विचाराः सन्ति? अहो, समीचीनोऽयं प्रश्नः। तत्र भारतीयज्ञानपरम्परायां वर्तते मूलविषयत्रयम्। लौकिकपरम्परा, पुनः लौकिकप्रयोजनमिति, लौकिकप्रयोजनात् परम्परा, परम्परात् दृष्टिः अर्थात् दृष्ट्या कथं नो अस्माकं ज्ञानपरम्परा इति आभासते, वस्तुतः परम्परा कीदृशी अस्ति, तदनन्तरं तेषां लौकिकप्रयोजनं कथं भवति इति अस्मिन् विषये मूलतः तत्र भारतीयज्ञानपरम्परायाम् उक्तमस्ति। इदानीं तत्र अनुन्मेषितः मार्गः इत्युक्ते कृषिपाकादिषु वर्तन्ते मार्गाः अनेकशः। कृषि इत्यादिषु ज्योतिषकृषिः इदानीमपि अनुद्घाटितः, तत्र कार्यं कर्तव्यम्। पाकशास्त्रे तु केनापि न कार्यकृतम् एतावता। प्रायशः राष्ट्रिय संस्कृत विश्वविद्यालये तिरुपतौ
किञ्चित् कार्यं प्रचलन् आसीत् IIT तिरुपति इत्यनेन। तदनन्तरं एतावता किमपि कार्यम् अद्यावधि न श्रुतम् अस्माभिः। तत्र पुनः पाकशास्त्रे वर्तन्ते विषयाः महान्तः, यथा ताम्बूलमञ्जरी। तत्र ताम्बूलनिर्माणपद्धतिः कीदृशी भवेत्, का प्रणाली तत्र प्रयोक्तव्या इति अस्मिन् विषये अपि तत्र वर्तते। कथं नो वने गते क्षत्रियः कथं नो तत्र भोजनं कुर्यात्, तस्मिन् विषये अपि तत्र क्षेमकुतूहलं, भोजनकुतूहलम् इत्यादिषु ग्रन्थेषु समीचीनतया तत्र उक्तमस्ति। तत्सर्वम् इदानीमपि अनुद्घाटितं कर्तव्यं च। तथैव वाक्चिकित्सा इति अस्मिन् विषये यद्यपि जेम्स् हार्ट्जेल्, सम्पूर्णानन्द मिश्र महाभागैः कार्यं कृतमस्ति, एतावता वैज्ञानिकी परीक्षा अस्माभिः संस्कृतक्षेत्रे न कृता, सापि कर्तव्या। तथैव ट्रैबल् साइन्सेस् तथा ट्रैबल् भाषा अर्थात् जनजातीय भाषा, जनजातीय विज्ञानम् इति अमुष्मिन् क्षेत्रे अपि अद्यावधि तावत् कार्यं न जातं, मया इदानीं क्रियमाणमस्ति। संस्कृतेन कथं नॉर्थ ईस्ट पूर्वोत्तरीय क्षेत्रे भारतस्य कथं नो संस्कृतेन तेषां संरक्षणं स्यात्, नाम तासां भाषाणां, जनजातीय भाषाणां संरक्षणं स्यात्, तासाम् अभिधाननिर्माणं, व्याकरणस्य निर्माणं च पाणिनीयदिशा कथं नु कर्तव्यं, तस्मिन् विषये एतावता अपि कार्यं न जातं। कांस्यपात्रादिषु पाकशास्त्रे पुनः यदि कुर्मः, कांस्यपात्रादिषु लौहपात्रादिषु आहारनिर्माणकृते कीदृशः प्रभावः अस्मत् शरीरे सञ्जायते, तद्विषये अपि इतोपि कार्यं कर्तव्यम् इति मम अत्र चिन्तनमस्ति। बहु शोभनं महोदय। अद्य वयं द्रष्टुं शक्नुमः यत् संस्कृतक्षेत्रस्य प्रचारः उत्तरोत्तरं जायमानः वर्तते। तर्हि इदानीम् अस्मिन् क्षेत्रे वृत्त्यर्थं नूतनमार्गाः के भवितुमर्हन्ति इत्यपि कृपया प्रतिपाद्यताम्। शोभनं, तत्र समीचीनः अयं प्रश्नः। किमिति तत्र प्रयोजनं नाम इति उक्तमासीत्, यमर्थम् अधिकृत्य प्रवर्तते तत् प्रयोजनमिति न्यायशास्त्रे। सत्यम्। अस्माकं मुख्यप्रयोजनं तु पुरुषार्थसिद्धिः, नाम धर्म अर्थ काम मोक्षपर्यन्तम् अस्माकम् अयं मार्गः। तर्हि इदानीम् अस्मिन् मार्गे एतावता संस्कृतस्य के वृत्तयः वर्तन्ते इति अपि अस्माभिः ज्ञातव्यम्। इदानीं जायमानानां तत्र अध्यापकः, शिक्षकः, लोकसेवा आयोगे वा भवतु, भाषाविद्, वैयाकरणः, लेखकः अथवा परियोजनसहायकः, प्रोजेक्ट् असिस्टेण्ट् इति भवति, भारतज्ञः, इण्डोलजिस्ट्, विधिज्ञः, वाक्चिकित्सकः, अनुवादकश्च एते वर्तन्ते एव। किन्तु एतस्मिन् समये कृत्रिमबुद्धिमत्ता इत्यादीनाम् आगमनात् अनन्तरम् अस्माकं संस्कृतज्ञानां स्थितिः का भवेत्? तर्हि तस्य प्रश्नस्य उत्तररूपेण एतद् वक्तुं शक्यते। प्रथमं तत्र वैकल्पिक ऐतिहासिकः, वैकल्पिक ऐतिहासिको नाम आल्टर्नेटिव् हिस्टोरियन्, संस्कृतज्ञः वैकल्पिक ऐतिहासिकाः भवितुम् अर्हन्ति, भारतीय ज्ञानपरम्पराविद् IKS स्पेशलिस्ट् भवितुम् अर्हन्ति, संस्कृत सङ्गणक भाषाविद् अर्थात् संस्कृत कम्प्यूटेशनल् लिङ्ग्विस्ट् NLP तन्त्रज्ञाः भवितुम् अर्हन्ति, कृत्रिम बुद्धिमत्तया पाठनं कर्तुं शक्नुवन्ति, मोटिवेशनल् स्पीकर्, प्रेरकवक्तारः संस्कृतज्ञाः भवितुम् अर्हन्ति। अवश्यमेव गीतां स्वीकृत्य, उपनिषदं च स्वीकृत्य प्रेरकवक्ता, प्राचीनकृषिविशेषज्ञाः भवितुम् अर्हन्ति, तर्कविशेषज्ञाः अपि भवितुम् अर्हन्ति। तत्र न्यायालये एव भवतु, विद्यालये एव भवतु, तर्कविशेषज्ञानाम् अत्यावश्यकत्वम् इदानीं जायते। इतोपि यदि वक्तुं शक्यते चेत् संस्कृतभाषा तथ्यविशेषज्ञः, संस्कृतभाषा अभियन्ता, संस्कृतविषयनिर्मातारः संस्कृतज्ञाः भवितुम् अर्हन्ति। बहु शोभनं महोदय। अद्य भवद्भिः अस्माकम् आमन्त्रणं स्वीकृत्य अत्र आगत्य वयम् उपकृताः। एतदर्थं वयं भूयो भूयशः आकाशवाणी पक्षतः धन्यतावादं ज्ञापयामः। धन्यवादाः। संस्कृतज्ञानां सर्वविषये शस्त्रे शास्त्रे सङ्गणके च आधिपत्यं स्यात्, तदेव सकामनया अहं धन्यवादान् व्यहरामि। सर्वेभ्यः नमांसे। निश्चयमेव आसीत् ज्ञानवर्धकः अयं संवादः। अयि प्रियाः श्रोतारः, अधुना क्रमो वर्तते संस्कृत दिग्दर्शनस्य। यथा कथ्यते अपि संस्कृतं भारतस्य वैभवम्।
अतः अस्मिन् प्रभागे अस्माकं सहयोगी पुरुषोत्तम शर्मा संस्कृतस्य प्रवर्धनाय जगति अनुष्ठिताः संस्कृतभाषायाः तत्सम्बन्धितानां च वार्ताः प्रस्तौति। केन्द्रीय संस्कृत विश्वविद्यालयेन ऐषमः कुलपति पुरस्काराणां घोषणा कृता। एते पुरस्काराः 7 श्रेण्यां विभक्ताः सन्ति। केन्द्रीय संस्कृत विश्वविद्यालयेन राष्ट्रिय युव दिवसावसरे 3 दिवसीया राष्ट्रिय संगोष्ठी समायोजिता। अस्यां संगोष्ठ्यां शास्त्रपद्धतिः, शास्त्रदृष्टिः, शास्त्रशिष्टिः चेति विषयाः परिचर्चिताः। श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालयेन 10 दिवसीय राष्ट्रिय प्राकृत व्याकरण कार्यशाला आयोजयिष्यते। एषा कार्यशाला आगामी शुक्रवासरे आरप्स्यते। अयि श्रोतृवृन्दाः, चलामस्तावत् बालश्रोतृभ्यः समर्पिते अग्रिमे बालावल्लरी प्रभागे। एतत्तु सर्वैः श्रुतम्। उत्तिष्ठत, जाग्रत, प्राप्य वरान् निबोधत। अतः एतत् वाक्यं मनसि निधाय आगच्छन्तु, शृण्मः अद्यतनीया स्वामी विवेकानन्द सम्बद्धा एका कथा, या प्रस्तौति अस्माकं सहयोगिनी साधना शर्मा। बालाः, अद्य अहं स्वामिनः विवेकानन्दस्य एकां कथां श्रावयामि। एकः जनः विवेकानन्दम् अवदत् यत् अहं परिश्रमं करोमि, किन्तु सफलतां न प्राप्तुं शक्नोमि। विवेकानन्दः तं स्वकुक्कुरं भ्रमणार्थं नेतुम् आह। यदा सः पुनः कुक्कुरेण सह आगतवान् तदा कुक्कुरः श्रान्तः आसीत्, परन्तु तस्य जनस्य मुखं प्रकाशमानम् आसीत्। तस्य कारणं पृष्टवान् स्वामी विवेकानन्दः। तर्हि सः जनः उक्तवान् यत् अहं तु मार्गे गच्छन् आसम्, किन्तु कुक्कुरः वीथिषु कुक्कुराणाम् अनुसरणं कुर्वन् आसीत्। एतद् एव जीवनस्य रहस्यम् उक्तं स्वामिना विवेकानन्देन, यत् गन्तव्यं गन्तुं स्थाने अन्येषां पश्चात् न धावतु। स्वं परिज्ञाय गन्तव्यस्य स्वयमेव निर्णयं कुरु, अग्रे च सरत। अनेन सफलतां प्राप्स्यति। धन्यवादः। समीचीना एषा कथा। प्रियाः सहृदयाः श्रोतारः, इदानीम् अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र अस्माकं सहयोगिनी मुदिता वेतालः श्रावयति संस्कृत, हिन्दी, मराठी भाषासु नानाविध वाक्यानि। प्रथमं वाक्यमस्ति सूर्यस्य गतिम् आधृत्य संक्रांति पर्व परिपाल्यते। पहला वाक्य है सूर्य की गति के आधार पर मकर संक्रांति मनाई जाती है। मराठी में सूर्याच्या गती अनुसार मकर संक्रांति हा पर्व साजरा होतो। द्वितीयं वाक्यमस्ति सौर माघ मासस्य प्रथमे दिने मकर संक्रांति पर्व आमान्यते। दूसरा वाक्य है सौर माघ महीने के प्रथम दिन मकर संक्रांति मनाई जाती है। मराठी में सौर माघ महिन्याच्या पहिल्या दिवशी मकर संक्रांतीचा सण साजरा केला जातो। तृतीयं वाक्यमस्ति अस्मात् दिनात् सूर्यः मकर राश्यां संचरति। तीसरा वाक्य है इस दिन से सूर्य मकर राशि में प्रवेश करता है। मराठी में या दिवसापासून सूर्य मकर राशीत प्रवेश घेतो। चतुर्थं वाक्यमस्ति मकरस्थे सूर्ये उत्तरायणम् अपि प्रारभते। चौथा वाक्य है सूर्य के मकर राशि में प्रवेश करने पर उत्तरायण आरंभ होता है। मराठी में सूर्याच्या मकर राशीत प्रवेशानंतर उत्तरायण प्रारंभ होतो। पंचमं वाक्यमस्ति भारतस्य विविध भागेषु अस्मिन् दिने बहवः कार्यक्रमाः आयोज्यन्ते। पांचवा वाक्य है भारत के विभिन्न भागों में इस दिन अनेक कार्यक्रम आयोजित किए जाते हैं। मराठी में भारताच्या विविध भागात या दिवशी पुष्कळ कार्यक्रम आयोजित केले जातात। धन्यवादाः। अहो सम्यक्, भवत्यै साधुवादाः। अयि श्रोतृजनाः, अधुना आगतो अस्ति समयः प्रस्थानवेलायाः, किन्तु अग्रिमे सप्ताहे अस्मिन्नेव काले एकम् अभिनवम् अङ्कमादाय पुनः उपस्थास्यामहे। किन्तु स्मर्यताम् यत् भवतां सहभागित्वं समर्थनमेव अस्मान् प्रेरयति। अतः भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपुष्टि प्रक्रियां च अवश्यमेव प्रेषयन्तु। अस्माकं ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। गमनात् प्राक् प्रार्थयामि यत्
सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः इति ओम नमो नमः।